सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते साईश्वराय। नमः सत्याय च सत्यसन्देशाय च नमः। प्रेम्णे च प्रेम प्रकाशाय च नमो। धर्माय च धर्म संस्थापकाय च नमः। शान्ति स्वरूपाय च प्रशान्ति निवासिने च नमः। सद्गुरवे च सुज्ञानप्रदाय च नमो। नित्यसच्चिदानन्दस्वरूपाय च निर्मलहृदयाय च नमः। प्रसन्नवदनाय च निराडम्बराय च नमो। मितभाषिणे चाल्पसन्तोषाय च नमः। सनातनधर्माय च सकलतत्त्वबोधकाय च नमो। दीनजनोद्धरणाय च दाहोपशमनाय च नमः। सर्वरोगनिवारकाय च उचितचिकित्साप्रदायकाय च नमो। विश्वविद्यालयस्थापकाय च सद्विद्याबोधकाय च नमो। निरन्तरग्रामसेवातत्पराय च नित्यसङ्कीर्तनप्रोत्साहकाय च नमः। सम्प्रदायपोषकाय च संस्कृतिपुनर्जीवकाय च नमो। वेदोद्धरणाय च वेदाङ्गवैभवाय च नमो। ज्ञानसिद्धिप्रदायकाय च सर्वयोगसाराय च नमः। सर्वरागसम्मेलनाय च सङ्गीतगानलोलाय च नमः। सर्वान्तर्यामिने च सुलभप्रसन्नाय च नमो। विश्वजनन्यै च विभूतिप्रसादकाय च नमो। लीलामानुषाय च लिङ्गोद्भवाय च नमो। ज्ञाननिर्मूलकाय च हृदयपरिवर्तकाय च नमः। सर्वमन्त्रसाराय च सर्वमतसमन्वयाय च ॐ नमः। श्री सद्गुरु साईनाथाय नमो नमः। ॐ शान्ति शान्ति शान्तिः। श्रीगुरवे नमः। हरिः ओम्। सत्यभावं च मे प्रेमभावं च मे धर्मभावं च मे शान्तिभावं च मे क्षमाभावं च मे ज्ञानं च मे श्रद्धा च मे बुद्धिश्च मे सुमतिश्च मे सुकृतिं च मे धीतिश्च मे सर्वभूतदया च मे निस्वार्थसेवा तत्परता च म इन्द्रियनिग्रहं च मे
कामदहनं च मे क्रोधविसर्जनं च मे लोभविध्वंसनं च मे मदविमोचनं च मे मोहनिर्मूलनं च मे मात्सर्यविनाशनं च मे सायिश्च मे सायि नाम च मे सायि भावं च मे सायि प्रेम च मे सायि चरणौ च मे सायि करुणा च मे सायि स्वरूपं च मे सायि स्मरणं च मे सायि सन्निधिं च मे सायि दर्शनं च मे सायि गानं च मे सायि गीतं च मे सायि वेदं च मे सायि संकल्पं च मे सायेव सर्वमयश्च मे सर्वस्य शरणागतिश्च मे शान्ति शान्ति शान्तिः। स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण मही महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु। ॐ